आ, मङ्गलं करोमि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन्नात्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम राष्ट्रं विश्वगुरुं पुनः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। अद्य अस्माकं नूतनः एका शृङ्खला प्रारभते। तस्य नाम विभक्तयः इति। विभक्तिः सामान्यरूपेण तु वयं जानीमः एव, परन्तु अत्र तेषाम् अधिकं विश्लेषणं वयं द्रक्ष्यामः। अद्य विभक्तिपरिचयः तथा प्रथमा विभक्तिः इति विषयः अस्ति। व्यवहारे अथवा सम्भाषणे वाक्यस्य प्रधानता भवति। वाक्यम् उक्त्वा उक्त्वा एव वयं सम्भाषणं कुर्मः। वाक्ये पदानि भवन्ति। एकं वाक्यं भवति, तत्र अनेकानि पदानि भवन्ति। पदेषु वर्णाः भवन्ति। एकस्मिन् पदे अथवा एकस्मिन् शब्दे अनेके वर्णाः भवन्ति। तत्र पदानि द्विधा विभक्तानि सन्ति। इत्युक्ते पदानां भेदः द्विधा अस्ति। द्विप्रकारकं भवति तत्र पदम्। एकं पदं भवति नामपदम् इति, द्वितीयं भवति क्रियापदम्। एतस्य अपरं नाम सुबन्तम् इति, क्रियापदम् इत्यस्य अपरं नाम तिङन्तम् इति अपि भवति। नामपद इति किं भवति? रामः, सीता, पत्रम् एवं नामपदानि। पुस्तकं, लेखने, हस्तः, मनुष्यः, किमपि। क्रियापदम् इत्युक्ते पठति, लिखति, नृत्यति, कार्यं यद् भवति क्रिया, तत् पठति, लिखति, नृत्यति, गायति, हसति, वर्तते, एवं तिङन्तानि भवन्ति क्रियापदानि। नामपदानि सुबन्तानि भवन्ति। तत्र द्वयोः अपि भेदः त्रिधा अस्ति। इत्युक्ते नामपद भवति, तत्रापि अन्तर्भेदः आगच्छति। एकः भेदः अस्ति लिङ्गम्, द्वितीयः विभक्तिः, तृतीयं वचनं। तत्र तिङन्तेषु अपि एवमेव भवति। लकारः भवति, 10 लकाराः सन्ति। वयं तेषां विषये पूर्वं पठितवन्तः। लकारेषु पुरुषः अपि भवति, प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। वचनं भवति एकवचनं, द्विवचनं, बहुवचनम् एवम्। अधुना वयं नामपदानां विषये अग्रे गच्छामः। अत्र परिचयः पूर्वं जातः अस्माकं। लिङ्गम् इति त्रिधा भवति, पुल्लिङ्गं, स्त्रीलिङ्गं, नपुंसकलिङ्गं। यथा सामान्यरूपेण रामः, वृक्षः, ग्रामः, स्त्रीलिङ्गं व्याघ्री, नदी, धेनुः, नपुंसकलिङ्गं पुस्तकं, नेत्रं, जलम्। एतत् वयं प्रायः सर्वे जानीमः एव। अग्रे आयाति वचनमपि त्रिधा भवति, एकवचनं, द्विवचनं, बहुवचनम् एवम्। अधुना यः मुख्यविषयः अस्ति अस्माकं, सः अस्ति विभक्तिः। विभक्तिः नामपदसम्बद्धा भवति। इत्युक्ते विभक्तिः अत्र आसीत् सुबन्तानामेव विभक्तिः भवति, न तु कदापि तिङन्तानां न भवति। स्मरन्तु, नामपदानि भवन्ति, तेषां तैः एव सम्बद्धा भवति विभक्तिः। विभक्तीनामपि भेदः अस्ति। तत्र 7 विभक्तयः भवन्ति। प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः, चतुर्थी विभक्तिः,
पंचमी विभक्तिः, षष्ठी विभक्तिः, सप्तमी विभक्तिः तथा संबोधनम्। विभक्तयः तु सप्त एव, संबोधनम् इति प्रथमायाः एव प्रकारः इति उच्यते। अग्रे ज्ञास्यामः वयम्। प्रथमा विभक्तिः यथा रामः अस्ति, द्वितीया विभक्तिः रामं पश्यामि, तृतीया रामेण सह गच्छामि, चतुर्थी रामाय नमः, पंचमी रामात् आशीर्वादं स्वीकरोमि, षष्ठी रामस्य आचरणं शुद्धम्। अत्र पश्यन्तु, प्रथमः शब्दः यः अस्ति तत्र विभक्तिः दृश्यते। सप्तमी अस्ति रामे बहवः गुणाः सन्ति। रामः रामं रामेण रामाय रामात् रामस्य रामे, तथा संबोधनं हे राम पापात् रक्षतु। एवं राम शब्दस्य एतानि रूपाणि एकवचने सन्ति। एवमेव द्विवचने भवन्ति, एवमेव बहुवचने भवन्ति। अत्र पर्यन्तं यदि प्रश्नः अस्ति चेत् पृच्छन्तु, नो चेत् अग्रे गच्छामः वयम्। महोदय, कारक और विभक्ति मध्ये किं भेदः अस्ति? समानः एव प्रायः। तत्र कारकाणां सूत्राणि अनेकानि, तत्र गूढः विषयः आगच्छति। हिन्द्यां तत्र प्रसिद्धमस्ति कर्ता ने कर्म को करण के, एवं तत्र आगच्छति करण के द्वारा। विभक्तिः इति सामान्यरूपेण संस्कृते एव उच्यते, हिन्द्यां प्रायः अधिकः उपयोगः नास्ति तस्य। अधुना विभक्तिः किमर्थं भवति अथवा आवश्यकता का अस्ति विभक्तेः, तस्य तेन किं किं भवति, तया किं किं भवति इति पश्यामः। वस्तुनिर्देशनाय विभक्तिः भवति। वस्तुनिर्देश इत्युक्ते कोऽपि अस्ति अथवा किमपि अस्ति, तस्य निर्देशः कुत्र अस्ति, कथम् अस्ति, कीदृशः अस्ति, तस्य व्यवहारः कथम् इत्यादिकं सर्वं विभक्त्या एव उच्यते। रामः अस्ति, अधुना राम इति शब्दस्य प्रथमा विभक्तिः अस्ति। चेत् रामः अस्ति इति वस्तुनिर्देशः भवति, अत्र वस्तुनः निर्देशः भवति। बालिका अस्ति। द्वितीयः विषयः आगच्छति, क्रियया सह सम्बन्धं वदति विभक्तिः। इत्युक्ते का क्रिया भवति, तया क्रियया यः कर्ता अस्ति तस्य कः सम्बन्धः अस्ति। यथा रामात् स्वीकरोमि, अधुना स्वीकरोमि इत्यस्य सम्बन्धः साक्षात् रामात् इत्यनेन अस्ति। रामात् स्वीकरणस्य कार्यं कस्मात् भवति, कस्मात् स्वीकरोति, अथवा दाता कः अस्ति, रामः अस्ति चेत् रामात् अहं स्वीकरोमि, साक्षात् सम्बन्धः विभक्तेः क्रियया सह भवति। तं सम्बन्धं दृष्ट्वा एव वयं तत्र का विभक्तिः अस्ति, प्रथमा द्वितीया तृतीया का विभक्तिः अस्ति इति वक्तुं शक्नुमः। यथा दुष्टं मारयामि, अधुना यदि अस्मात् वाक्यात् दुष्टम् इति अपसारयतु, मारयामि, अधुना एतत्तु मारयामि अस्ति परन्तु अर्थः न निर्गच्छति, वाक्यस्य निर्माणं न भवति। तस्मात् दुष्टं मारयामि, अत्र द्वितीया विभक्तिः अस्ति। द्वितीया विभक्तिः अस्ति, तस्मात् कारणात् मारयामि इत्यनेन सह सम्बन्धः तस्य भवति। अग्रे अवगम्यते खलु? यदि प्रश्नः अस्ति चेत् मध्ये अपि प्रष्टुं शक्नुवन्ति। प्रथमा विभक्तिः आगच्छति। प्रथमा विभक्तिः इति कठिनः नास्ति कोऽपि विषयः। तत्र सामान्यरूपेण वस्तुनिर्देशना यदुक्तं तत्सर्वं प्रथमा विभक्तिना एव क्रियते। प्रथमा विभक्तिः तस्य रूपाणि कथं? सामान्यतः पुल्लिङ्गे रामः रामौ रामाः इति पुल्लिङ्गं, सीता सीते सीताः स्त्रीलिङ्गं, गृहं गृहे गृहाणि इति नपुंसकलिङ्गम्। प्रथमा विभक्तेः
अधिक उपयोगः तु भवति, परन्तु तत्र विशेष अधिकनियमाः केऽपि न सन्ति। यथा यदा कर्तरिप्रयोगः भवति तदा कर्ता यः भवति तस्य सर्वदा प्रथमा विभक्तिः एव भवति। एषः विषयः मुख्यः अस्ति। कर्तरिप्रयोगः इत्युक्ते कर्तरी प्रयोग में कर्ता की प्रधानता होती है, जो करने वाला होता है उसकी प्रधानता होती है, उसी के अनुसार क्रिया का भी परिवर्तन होता है। कर्तरी प्रयोगे आम प्रश्नः अस्ति। आम यदा महोदय यदा वयं फलस्य प्रथमा विभक्ति पश्यामः तत्र महोदय अस्ति तिष्ठतु प्रतिध्वनिः आगच्छति, एको भवति। अन्ये सर्वे म्यूट् कुर्वन्तु, केवलं यः वक्तुम् इच्छति सः वदतु। आम् यदा वयं फलस्य प्रथमा विभक्ति पश्यामः तत्र अस्ति फलं फले फलानि, किन्तु अत्र अस्ति गृहं गृहे गृहाणि, तु कुत्र न भविष्यति कुत्र अण भविष्यति इति प्रश्नः। ण न इति विषयः बहु सम्यक् अग्रिमासु कक्षासु आगमिष्यति। यदि अत्र वयं गच्छामः चेत् इत्युक्ते भिन्नः विषयः अस्ति, बहूनि नियमानि सन्ति तत्र। सामान्यरूपेण अहं वदामि, यदि र आगच्छति अथवा श आगच्छति, एवं र आगच्छति अथवा श आगच्छति, तत्र नकारस्य णकारः भवति। अग्रे आगमिष्यति, सः विषयः अग्रिमासु कक्षासु आगमिष्यति। गृहं गृहे गृहाणि, फलं फले फलानि इति अग्रे भविष्यति। कर्तरिप्रयोगे कर्ता सर्वदा प्रथमा विभक्त्यां भवति। कर्तरिप्रयोगः द्विधा भवति, वस्तुतः त्रिधा अस्ति, परन्तु कर्तरि कर्मणि इति मुख्यः। कर्तरिप्रयोगे कर्ता यः भवति तस्य प्रधानता भवति। कर्ता सर्वदा प्रथमा विभक्त्यां भवति कर्तरिप्रयोगे। यदि कर्मणि प्रयोगः अस्ति चेत् तस्य तृतीया विभक्तिः भवति। तद् अग्रे पश्यामः, परन्तु सर्वदा स्मरन्तु, यदि कर्तरि प्रयोगः अस्ति चेत् कर्ता प्रथमा विभक्त्यामेव भवति। अग्रे आकारान्ताः अकारान्ताः इकारान्ताः ईकारान्तः आकारान्तः उकारान्तः ऊकारान्तः एवं शब्दाः बहवः सन्ति। अकारान्तः इत्युक्ते अकारः अन्ते अस्ति, इकारः अन्ते अस्ति। यथा अत्र सीता इति शब्दः आकारान्तः अस्ति, यतोहि सीता आ इति श्रूयते, तत्र एवमस्ति। सी प्लस त आगच्छति, अन्ते आ आगच्छति। यस्मिन् शब्दे अन्ते यः स्वरः अस्ति तस्य स्वरस्य आधारेण एव सः शब्दः अकारान्तः इकारान्तः ईकारान्तः इति वयं द्रष्टुं शक्नुमः। तथा अकारान्तः अस्ति ईकारान्तः, सर्वेषामपि विभक्तिरूपाणि भिन्नानि भवन्ति। यदि यथा रामः अस्ति, रामः रामौ रामाः, रामं रामौ रामान्, एवं एतस्य रूपाणि चलिष्यन्ति। सीता अस्ति चेत् भिन्नानि रूपाणि भवन्ति। अत्र गुरुः इति उकारान्त पुल्लिङ्गशब्दः अस्ति, तस्य रूपाणि भिन्नानि भविष्यन्ति। एवमेव प्रत्येकं शब्दस्य अन्ते कः अस्ति इत्युक्ते अन्ते कः स्वरः अस्ति, तदनुसारेण एव तस्य रूपाणि भिन्नानि भवन्ति। आम्, अत्र पर्यन्तं कस्यचिदपि प्रश्नः अस्ति वा एतस्मिन् विषये? अस्तु चेत् वयम् अग्रे गच्छामः। प्रथमा विभक्तिः इति सरलः विषयः, तेन एव सम्बद्धः भवति सम्बोधनम्। सम्बोधनम् इत्युक्ते कमपि जनं वयम् आह्वयामः तदा सम्बोधनम् इत्यस्य उपयोगः क्रियते।
कुत्रचित् सम्बोधनस्य एवमपि नाम भवति प्रथमा सम्बोधनम् इति। इत्युक्ते यतोहि प्रत्येकं विभक्तेः प्रत्येकं वचनानुसारेण भिन्नाः प्रत्ययाः भवन्ति। एकवचनस्य भिन्नः प्रत्ययः भवति, द्विवचनस्य भिन्नः, बहुवचनस्य भिन्नः, द्वितीया विभक्तेः एकवचनस्य, द्विवचनस्य, बहुवचनस्य सर्वेषां भिन्नाः प्रत्ययाः भवन्ति। परन्तु प्रथमा विभक्तेः तथा सम्बोधनं द्वयोः समानाः प्रत्ययाः भवन्ति। तस्मात् कारणात् सम्बोधनमिति भिन्नरूपेण विभक्तिः नास्ति। प्रथमा विभक्तेः एव किञ्चन रूपम् अस्ति। तस्मात् प्रथमा सम्बोधनम् इति अपि कुत्रचित् नाम लिखितं भवति। यथा अत्र केवलं एतत् स्मरन्तु, प्रथमा विभक्तेः तथा सम्बोधन द्वयोः मध्ये एकवचनस्य एव रूपभेदः भवति। यथा अत्र अस्ति प्रथमा विभक्ति एकवचनम् अस्ति रामः। यदि संबोधनं कुर्मः चेत् राम इति आगच्छति। यथा सीता अस्ति इति, एतस्य संबोधनं भवति सीते इति। केवलं प्रथमा विभक्तिः तथा संबोधनं द्वयोः मध्ये एकवचनस्य रूपेषु एव भेदः भवति, न तु अन्यवचनेषु। ये बात समझ में नहीं आई। आम्, हिन्द्यां वदामि। प्रथमा विभक्ति तथा संबोधनम दोनों के मध्य केवल एक वचन के रूप का ही भेद होता है। यथा जैसे कि रामः, रामो, बहुवचनं भवति रामाः। यदि हम संबोधन के रूप को देखेंगे तो वहां पर संबोधन एक वचनम आगच्छति राम, तत्र विसर्गः, अत्र विसर्गः अस्ति, अत्र विसर्गः नास्ति। परन्तु द्विवचनं भवति, द्विवचन होता है रामौ, बहुवचन होता है रामाः। ये समान है, ये भी समान है और ये भी समान है। संबोधन और प्रथमा विभक्ति दोनों के मध्य केवल एक वचन के रूप का ही भेद होता है, किसी भी शब्द के। अन्य वचनों के रूप का भेद नहीं होता है। अधुना अवगतम्? आप समझ गए क्या? हरि ओम, श्रूयते वा ध्वनिः? श्रूयते। आम्, अस्तु। यथा सीता, सीते, सीताः, ये एक वचन प्रथमा विभक्ति के रूप हैं। संबोधन में इनका रूप हो जाता है सीते, एक वचन का रूप है। जैसे प्रथमा विभक्ति के द्विवचन और बहुवचन का रूप था, वैसे ही संबोधन के भी द्विवचन और बहुवचन का रूप समान रहता है। सीताः, केवल परिवर्तन एक वचन के रूप में ही होता है प्रथमा विभक्ति और संबोधन के मध्य में। ये स्मरण की है। तत्र स्मरणम् अस्माभिः तत्र स्मरणं कर्तव्यं, कस्य शब्दस्य रूपं किं भवति, कथं भवति, कथं रूपाणि चलन्ति इति वारं वारं यदि पठामः चेत् स्मरणं भवति। आम्, वस्तुनिर्देशः कः भवति, क्रियया सम्बन्धः, अथवा अत्र कोऽपि प्रश्नः चेत् कृपया पृच्छन्तु। महोदय, मम
मम भ्राता पृष्टवान् यत् कः शब्दः पुल्लिङ्गः अस्ति, कः शब्दः स्त्रीलिङ्गः। तर्हि अहम् उक्तवान् यत् यदि अन्ते अकार और इकार भविष्यति तर्हि पुल्लिङ्गः, अच्छा यदि अन्ते आकार दीर्घ इकारान्त भविष्यति तर्हि स्त्रीलिङ्गः। किमिदं सत्यं सम्यक् अस्ति, सही है? आम् आम् वदामि। आम् सम्यक्, उत्तमः प्रश्नः। यथा रामः इति शब्दः अस्ति, पश्यन्तु, तथा कोऽपि एकः नियमः नास्ति यत् तेन नियमेन वयं ज्ञातुं शक्नुमः यत् एषः शब्दः पुल्लिङ्गशब्दः, एषः स्त्रीलिङ्गशब्दः, एषः नपुंसकलिङ्गशब्दः। कोऽपि एकः नियमः नास्ति, केवलं तस्य अभ्यासं कृत्वा कृत्वा एव ज्ञातुं शक्नुमः। संस्कृते केवल शब्दों का अभ्यास करके ही हम जान सकते हैं कि इस शब्द का लिंग क्या है। नहीं तो परंतु प्रारंभ में जब पढ़ते हैं तो एक ट्रिक के रूप में बताया जाता है, युक्ति के रूप में बताया जाता है कि जिस शब्द के अंत में अ आए वो पुल्लिंग शब्द है, जिसके अंत में आ आता है वो स्त्रीलिंग शब्द है, जिसके अंत में म ऐसा उच्चारण आता है वो नपुंसकलिंग शब्द है। ऐसा सामान्य रूप से होता है, परंतु एवं आवश्यकं नास्ति। अग्रे यदा वयं पठामः चेत् तत्र भिन्नता बहु भवति। यथा एकः शब्दः अस्ति विश्वपा। अधुना एषः शब्दः पुल्लिङ्गशब्दः अस्ति। ते एवं न वयं वक्तुं शक्नुमः सर्वदा तत् सः नियमः न भवति। आम्, परन्तु प्रारम्भिकस्तरे वयं तत् ज्ञातुं शक्नुमः, तत् स्वीकर्तुं शक्नुमः। यथा महोदय उक्तवती, अन्ते अकारः अस्ति चेत् पुल्लिङ्गशब्दः, अन्ते आकारः अथवा इकारः अस्ति दीर्घ इकारः। यथा नदी इति अत्र दीर्घ इकारः अस्ति चेत् स्त्रीलिङ्गम् अस्ति, परन्तु ह्रस्वैकार हरिः इति शब्दः अस्ति, एषः शब्दः पुल्लिङ्गः अस्ति। अभ्यासं कृत्वा एव वयम् एतत् ज्ञातुं शक्नुमः। तथा जिस प्रकार से हिंदी भाषा में होता है उस वस्तु के अनुसार लिंग का निर्धारण कर दिया जाता है, वैसा भी नहीं है, इसका भी ध्यान रखें। एवं कोऽपि एक विशेषः अथवा एकः नियमः नास्ति, तत् अभ्यासेन एव शक्यम्। अवगतं वा महोदय? आम्। आम्, अस्तु। अन्यस्य कस्यचित् प्रश्नः? सुबन्तं तिङन्तं यदि नास्ति चेत् अहम् इतोपि एतेषां विवरणं किञ्चित् दातुम् इच्छामि। सुबन्तम् इति सुप् अन्ते अस्ति इति। सुप् अन्तम् एवम् इत्युक्ते सुप् अन्ते अस्ति येषां शब्दानां ते शब्दाः भवन्ति सुबन्तशब्दाः। सुप् इति किम् अस्ति? विभक्तिं यदि पठामः तत्र प्रत्ययाः भवन्ति, प्रत्येकं विभक्तेः प्रत्येकं वचनस्य भिन्नः भिन्नः प्रत्ययः भवन्ति चेत् प्रथमः प्रत्ययः अस्ति सु इति, तस्मात् कारणात् सु इति स्वीकृतम्। अन्ते इत्युक्ते सप्तमी विभक्ति बहुवचनम् आगच्छति, अन्ते प आगच्छति। अहं न विस्मरामि प्रत्ययस्य पूर्णं नाम विस्मरामि, परन्तु अन्ते प आगच्छति चेत् तस्मात् कारणात् सुप् इति स्वीक्रियते। प्रथमः प्रत्ययः अन्तिमः प्रत्ययः सुप् इति आगच्छति। कोऽपि जानाति वा तस्य पूर्णं नाम, एतस्य अन्तिमप्रत्ययस्य? अस्तु, एवमेव तिङन्तानां विषये अपि भवति। सुबन्त प्रत्ययों के नाम बताने। किम्? सुबन्त प्रत्ययों के नाम बताने। आमाम्, अन्तिमः प्रत्ययः कः भवति?
सुप्रत्ययः। न, सप्तमी बहुवचनम्। अहं सूत्रं जानामि। सौजसमौ षष्ठाभ्यां विसर्गेभ्यां व्यस्गतिभ्यां व्यस्गसो साम गयो सुप्। सुप्, आम् आम् आम्, अस्तु अस्तु। आं चेत् सुप् एव अस्ति, सत्यं, धन्यवादः। सुप् अस्ति इत्युक्ते तस्मात् कारणात् एतेषां नामपदानां विभक्तिरूपाणि येषां चलन्ति तेषां भवति सुबन्त, ते शब्दाः सुबन्तशब्दाः भवन्ति। तिङन्तविषये अपि एवम् अस्ति। सप्तमी व्यक्त्यात् एकवचने गीस् ओस् सुप् इति सप्तमी। अस्तु महोदय, अस्तु, धन्यवादः। आम्, तिङन्त, तिङन्तम् इति एतेषां विषये अपि तथैव अस्ति। प्रथमः प्रत्यय, अहं न प्रत्ययं तु न स्मरामि, परन्तु तिप् एवं किमपि भवति, अन्ते ङ इति आगच्छति। आम्, तिप् तस्जि सिप् वस् वस् तिप्तस्थ तिप्तस्जि सिप्तस्थ वस् तिप्तस्जि सिप्तस्थ। हाँ, तिप् वस् मस् ता ताम झा था थाम ध्वम इड् वहि महिं। महिं, आम्, आत्मनेपदी रूपम् अन्ते इड् वहिं महिं एवम् आगच्छति। तस्मात् कारणात् तिङ् इति उच्यते। इत्युक्ते क्रियापदानां रूपाणि चलन्ति चेत् तिङन्तानि भवन्ति, विभक्तिरूपाणि चलन्ति तत्र सुबन्तानि भवन्ति इति सामान्यः। अग्रे यदा पठामः चेत् यथा महोदय सूत्राणि वदति तदा वयम् अग्रे स्मर्तुं शक्नुमः। आम्, अद्य एतावदेव। कोऽपि प्रश्नः चेत् कृपया पृच्छन्तु, नो चेत् समापयामः। श्वः अस्माकं द्वितीया विभक्तिः भविष्यति। तत्र बहु मुख्यः, यतोहि विभक्ति कुत्र कुत्र भवति, द्वितीया विभक्तेः प्रयोगः कुत्र कुत्र भवति, उपपद विभक्तिः अपि भवन्ति, तत्र के शब्दाः आगच्छन्ति इति वयं श्वः ज्ञातुं शक्नुमः। अत्र अस्यां कक्षायां यद्यत् पाठ्यते तत्र अस्माकं सम्भाषणाय आवश्यकम्, इत्युक्ते यावत् सम्भाषणाय आवश्यकं तावत् अत्र अस्ति। कृपया यत् यत् पाठितमस्ति अत्र तस्य उपयोगं सम्भाषणे कर्तुं प्रयासं कुर्वन्तु, तदा एव लाभः। महोदय, अहं किञ्चित् शब्दानाम् अर्थं ज्ञातुम् इच्छामि। आम्, चीट्, चीट् इत्युक्ते किम्? चीट् किं न अवगतम्। न, चेत्, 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 ओ, हाँ, एतद् वदति वा चेत्? अर्थम् एतदेव चेत् न, एतस्य विषये एव पृच्छति वा? अहम् अस्य शब्दस्य अर्थं पृच्छामि। आम् आम् आम्, चेत् इति कथं वदामि, यदि इति चेत् भवति, एवं स्वीकरोतु। यदि ऐसा होता तो ऐसा हो जाता। तो इति, यदि अहं श्वः गच्छामि चेत् समयात् तत्र प्राप्स्यामि, तो इति भवति खलु। यदि मैं कल समय पे जाता तो वहाँ समय से पहुँच जाता। चेत् इति अत्र वक्तुम्। आम्, यदा तदा, चेत् अथवा नो चेत्, यदि तर्हि, एते प्रायः समानाः अर्थाः। अस्तु। एते आमाम्, यथोपि, आम्, यथोपि, यथापि भवेत्, क्योंकि हिंदी यथोपि तो, भवति। ओ, यतो ही वदति भवति। अच्छा, अस्य अर्थं किं? क्योंकि, यतो हि इति वदति खलु। आम्, अत्र एवम् अस्ति एषः, यतः हि, अत्र मेलनं भवति तदा यतो हि इति सिद्ध्यति। आम्, एतस्य तदेव क्योंकि इति अर्थः।
बिकॉज क्योंकि इति किल किल इत्युक्ते आम् किल इति भवति यथा भवती संस्कृतं वदति किल आप संस्कृत जानती हो ना अत्र हिन्द्यां न इति यः भावः अस्ति तस्य भावस्य तं भावं वक्तुं किल किल अग्रे अस्ति खलु इतोपि अस्ति ननु एवं नु एते शब्दाः उपयुज्यन्ते समानार्थकाः आम् प्रायः सर्वे समानाः यथा हिन्द्यां भवति आपने कल भोजन किया था ना तस्य भावं वक्तुं भवान् ह्यः भोजनं कृतवान् किल एवं भवतः निश्चयात्मकाः शब्दाः सन्ति हा? एते निश्चयात्मक शब्दाः सन्ति किल खलु ननु आम् निश्चयात्मकः अपि अस्ति परन्तु प्रश्नात्मकः अपि अस्ति इत्युक्ते वयं पृच्छामः परन्तु अस्माकं निश्चयः अपि तत्र वर्तते भावप्रधानाः शब्दाः सन्ति एते तत्र उदाहरणेन वयं सम्यक् रूपेण ज्ञातुं शक्नुमः यदा भवान् संस्कृतवक्ता अस्ति किल भवान् संस्कृतं वदति खलु एवं और यदि संस्कृत में बोलना हो किसी का तो किसी का के लिए किम शब्दं भविष्यति किसी का किसी भवति हाँ कस्यचित् इति तो कस्यचित् तु भविष्यति हा कस्यचित् तु एकवचने भविष्यति बहुवचने किं भविष्यति केषाञ्चित् केषाञ्चित् चित्चन अत्र चित् प्रत्ययः अस्ति इतोपि एकः भवति चन् प्रत्ययः चन् तत् अग्रे आगमिष्यति अग्रिमासु कक्षासु आगमिष्यति धन्यवादः महोदय धन्यवादः अस्तु समापयामः वयम् अद्यतनीकक्षायाः विषये कस्यचित् कोऽपि प्रश्नः चेत् पृच्छन्तु अद्य तु सरलः एव विषयः आसीत् प्रथमाविभक्ति इत्यत्र अधिकपाठनस्य विषयः नास्ति सम्बोधन तथा प्रथमाविभक्त्यां एकवचनस्य रूपभेदः भवति अन्ययोः द्वयोः वचनयोः न भवति इति मुख्यः तथा सुबन्तं किं भवति तिङन्तं किं भवति इति वयं दृष्टवन्तः महोदय पीपीटी कुत्रापि पोस्ट करोति वा एतत् पीपीटी नास्ति एतत् तु अहं स्वयमेव लिखामि तथा च एतानि चलचित्राणि यूट्यूब् मध्ये अपि सन्ति अस्माकं संस्कृतसंवादस्य तदस्ति यूट्यूब् वाहिनी अस्ति अस्तु संस्कृतसंवादस्य नामे अस्ति वा आम् तदेव नाम तत्र भवती सर्वाणि चलचित्राणि प्राप्तुं शक्नोति अस्तु अद्य पर्यन्तं सर्वदा कक्षा भविष्यति प्रतिदिनं आम् रविवासरं विहाय सर्वदा कक्षा भवति 9 एव आम् 9 अद्य तु अधिकः समयः जातः लघुकक्षा एव अस्ति सामान्यः विषयः सम्भाषणाय आम् शान्तिमन्त्रं वदामि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः शान्तिः शान्तिः